सिमरन आरंभं करोतु। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदी। एवमस्ति। द्विसहस्र चतुष्षष्ट्यधिक-द्विसहस्र मन्ये अस्माकं सूत्रसङ्ख्या। अस्तु, तर्हि 2064 ओके। ततः वयम् अग्रे गच्छामः। इतः इदानीम् अग्रिमं सूत्रमस्ति, अन्तिमं सूत्रमासीत् एतत् सूत्रं कृतमिति एकशालायाष्टजन्यतरस्याम् इति सूत्रं जातम्। तदनन्तरसूत्रमस्ति कर्कलोहितापि अभवत्। कर्कलोहितादिकमपि अभवत् वा? ओके ओके गुड्। अस्तु अस्तु। पूगान्यो अग्रामणी पूर्वात् इति अग्रिमं सूत्रम्। ओके, तत्र अस्तु, पूगशब्दस्य एक पूग इत्युक्ते कश्चन गणः, सङ्घः, तेषां यदा तत्र विवरणं दत्तमस्ति। अनियतवृत्तयः, नानाजातीयाः अनियतवृत्तयः अर्थकामप्रधानाः सङ्घाः पूगाः। पूगाः इत्यस्य विवरणं तत्र दत्तमस्ति। तदा एवं तेषां विवरणम् अस्ति। अर्थात् तेषु भिन्नभिन्नजातीयाः भवन्ति। तदनन्तरं तत्र भिन्नजातीयाः, अनन्तरम् अनियतवृत्तयः, विशेषतया तेषाम् एका वृत्ति इति तु नास्ति। अनियतवृत्तयः अर्थकामप्रधानाः, तेषां जीवने अर्थकाम इति प्रधानाः, तेषां जीवनं तदेव अस्ति। सुखलोलुपाः अर्थसम्पादने निरताः तादृशाः जनाः भवन्ति। तादृशाः पूगाः इति उच्यन्ते। तादृशगणाः भवन्ति, सङ्घाः भवन्ति, ग्रुप् भवन्ति, तादृशपूग इत्युच्यते। इति पूगशब्दस्य तत्र अर्थः। तर्हि पूगाद् ञः, तत्र पूगवाचकशब्देभ्यः, पूगविशिष्टशब्देभ्यः, पूग इति स्वरूपं नास्ति। तत्र पूग इति स्वरूपं नास्ति। तत्र तादृशगणः भिन्नभिन्ननाम्ना तेषां व्यवहारः भवति। तर्हि तत्र अर्थग्रहणं करणीयम्। पूगाद् ञ प्रत्ययः भवति अग्रामणि पूर्वात्। अग्रामणि पूर्वात् इति अस्ति। अग्रामणि पूर्वात् पूगवाची प्रातिपदिकात् स्वार्थे ञ प्रत्ययः भवति इति तत्र आशयः। परन्तु तत्र एवमस्ति, अग्रामणि पूर्वात्, ग्रामणी शब्दः यस्य पूर्वं नास्ति, तादृश पूगवाचकशब्दात् इति अर्थः। ग्रामणी शब्दः नाम ग्रामणी इति तेषां नेता अथवा तादृश तेषां ग्रामणी इति ग्रामस्य नेता भवति, ग्रामं नयति इति ग्रामणी। तत्र तादृशनाम यदि पूर्वं नास्ति चेत् तस्य सङ्घस्य, तर्हि तादृशशब्देभ्यः किं भवति, तादृशपूगवाचकशब्देभ्यः पूगवाची प्रातिपदिकात् स्वार्थे ञप्रत्ययः भवति इति भवति। अत्र इव इति नास्ति, इव इत्यपि अत्र नास्ति। इवार्थो निवृत्तः व्याख्यानात्। यदि तत्र इवार्थः नास्ति, एतावत्पर्यन्तम् इवार्थे
इवार्थः चलति, उपमानार्थः चलति स्म। इदानीम् उपमानार्थः तु इदानीं नास्ति, उपमानार्थः इदानीं सद्य नास्ति, तदेव इवार्थः निवृत्तः इति अस्ति। इवार्थः निवृत्तः, इवार्थः तु निवृत्तः अस्ति तत्र। तदनन्तरं पुनः किमस्ति, तावदेव अस्ति। इवार्थः निवृत्तः नानाजातीयाः अनियतवृत्तयः अर्थकामप्रधानाः सङ्घाः पूकाः तद्वाचकात् स्वार्थे ञप्रत्ययः स्यात्। स्वार्थ तदारम्भे एव वयं प्रकरणस्य नाम एव स्वार्थिकप्रकरणम् इति अस्ति। विशेषार्थः न भवति, स एव अर्थः भवति। तत्र पश्यतु, लोहितध्वज्यः इति एकः पूकः, एकः सङ्घः तादृशः। तस्मिन् विषये भवतां पुस्तके हिंदी भाषया किञ्चित् कदाचित् भवतां हस्ते यत् पुस्तकमस्ति तत्र कानिचन किञ्चित् विवरणं दत्तमस्ति पूगविषयकम्। अनन्तरं भवन्तः पठन्तु तत्, कारणं तस्य तादृशविषये तु अहम् इदानीं विवरणं न करोमि, महान् समयः भवति। तस्य पूगो नाम किं, कति प्रकारपूगाः सन्ति, पाणिनिकाले पूगाः आसन् वा, तथा तादृश महाभारतकाले पूगाः इत्यादि विषये भवतां पुस्तके तत्र अधः एक नोट् स्यात्। कदाचित् मम हस्ते यत् पुस्तकमस्ति तदेव अस्ति चेत्, अन्यथा यदा कदाचित् अहं समयं निष्कास्य किञ्चित् एकं तस्य फोटो स्वीकृत्य अहं गणे स्थापयामि। तावत् इदानीं बहु दीर्घविवरणं दत्तं, तद् पूर्णम् इदानीं भवन्तः पठित्वा अवगन्तुं शक्नुवन्ति। कथा अस्ति, तत् केवलं हिन्दीभाषायां कथा लिखिता अस्ति, भवन्तः अपि अवगन्तुं शक्नुवन्ति। अस्तु, तस्मात् अहं साक्षात् विषयमेव अग्रे नयामि, तावद् विवरणं न करोमि। परन्तु पूगशब्दस्य सामान्यविवरणं मया दत्तं। तत्र अस्ति च नानाजातीयाः अनियतवृत्तयः अर्थकामप्रधानाः गणसङ्घाः पूगाः तद्वाचकात् स्वार्थे ञ स्यात् इति। लौहितध्वज्यः इति तत्र उदाहरणम्। एकः सङ्घमस्ति, एकः सङ्घः, तस्य लोहिता ध्वजा यस्य सः, तस्य गणस्य एतद् ऐडेण्टिटि इति अस्ति, लोहिता ध्वजा यस्य सः इति। अर्थात् तेषां यदा ध्वजः भवति, रक्तवर्णस्य ध्वजः भवति तेषां, तद् तेषाम् ऐडेण्टिटि, तेषां परिचयः। तादृशपूगः एकः, तेषां परिचयः भवति रक्तवर्णस्य ध्वजः, तेषां परिचयः। तर्हि तादृश पूगः सङ्घः इत्यर्थे कः प्रयोगः, लौहितज्यः, लौहितध्वज्यः इति तद् सः शब्दः। लौहितध्वज्यः, लाल ध्वज वाला संघ इत्यर्थः। इत्युक्ते लोहिता ध्वजा यस्य सः इति लौहितध्वजः, स एव लोहितध्वज्यः, स एव। स्वार्थे ज प्रत्ययः अस्ति खलु, स्वार्थे ज प्रत्ययः अस्ति। तर्हि लोहितध्वजः एव लौहितध्वज्यः, लोहितध्वजः एव लौहितध्वज्यः। भेदः नास्ति, अर्थे भेदः नास्ति। तर्हि तत्र कथं रूपं भवति, लोहितध्वज इति शब्दात् ञ इति प्रत्ययः भवति, ञ प्रत्ययः भवति। ञ प्रत्ययः भवति चेत् लोहितध्वज य इति अवशिष्यते। नित्यस्ति इति कृत्वा आदिवृद्धिः भवति। तर्हि लौहितध्वज य यस्य इति च इति अकारलोपः भवति। तर्हि तत्र एवं लौहितध्वज्यः इति लौहितध्वज्ये इति प्रातिपदिकं भवति। तस्मात् एवं पुनः प्रविभक्तिकार्ये लौहितध्वज्यः इति रूपं भवति। पूगशब्दे इव अपरः कश्चन शब्दः अस्ति व्रातः। व्रातः इत्यपि शब्दः अस्ति। व्रातः नाम तेषां किं कार्यमस्ति, व्रातो नाम तत्र भारोद्वहनादि शरीरायास जीवनात् नानाजातीयानाम् अनियमितवृत्तीनां सङ्घः व्रातः। किञ्चित् भिन्नमस्ति व्रातः। मनोरमायां पश्यतु। अत्र अस्ति व्रातः इति, भारोद्वहनादि शरीरायास जीवनात् नानाजातीयानाम् अनियतवृत्तीनां सङ्घः व्रातः
एतेषां किञ्चित् भिन्नजीवनवृत्तिः अस्ति। भारोद्वहनं भवतु अथवा शारीरिक आयास मल्लखम्ब इत्यादिकं जीवनात् नानाजातीयाः भवन्ति। तत्रापि तादृश अनियतवृत्तयः तेषाम् एवमेव जीवनं वृत्ति निश्चिता नास्ति। वृत्ति निश्चिता नास्ति। तादृशानां संघः व्रातः इति वयम् एतस्मिन् विषये पठितवन्तः। भवन्तः स्मरन्ति वा इति गतजन्मनि पठितवन्तः। गोत्रे कुञ्जादिभ्यः ष्पञ् इति एकं सूत्रं पठितवन्तः। तदनन्तरं पुनः व्रातस्पञोरस्त्रियाम् इति एकं सूत्रं पठितवन्तः। 1100तमं सूत्रं तत् अपत्याधिकारप्रकरणे वयं पठितवन्तः। व्रातवाजिभ्यः स्पजञ्जेत् कथम् उच्चारणं करणीयमिति न ज्ञायते। च भ ञ स्मञ इति अन्तेभ्यः च स्वार्थे ञ प्रत्ययः स्यात् इति एकं सूत्रमस्ति। 1100तमं सूत्रं पश्यतु। तस्यैव सूत्रस्य उल्लेखः अत्र दत्तः अस्ति। तत्र भवतां पुस्तके पश्यतु। वादस्फजोरस्त्रियाम् इति तत्र अस्ति। तत्र व्रातः कापोतपाक्यः इति, स्फञ् कौञ्जायन्यः इति, तत्र व्राघ्नायन्यः इति तत्र उदाहरणानि दत्तानि सन्ति। तर्हि तत्र एवमस्ति, व्रातशब्दः इतः पूर्वमपि आगतः शब्दः। व्रातशब्दः नवीनः नास्ति। तर्हि ते तादृशविषये पूर्वमपि सूत्रम् आगतमस्ति इति आचार्यः तत्र स्मारयति। तदेव व्रातस्फञोरस्त्रियाम् इति सूत्रं तत्र प्रसङ्गवशात् आचार्यः तत्र तस्य उल्लेखं कृतवान् अस्ति। तस्मात् तस्य उदाहरणानि अपि तत्र व्रातविषये एवम् उक्तम्। एकव्रातः तेषां वैशिष्ट्यं तत्र दर्शयति। कापोतपाक्यः, तत्र ते एवं भवन्ति। तादृशः कश्चन गणः अस्ति। ते कपोतान् खादन्ति। कपोतः इति कबूतर। तर्हि कपोतान् पचति। तत् तं पक्षिविशेषं गृहीत्वा पाकं कृत्वा खादन्ति। तर्हि तादृश एकव्रातः, व्रातः इति गणः, सङ्घः। तादृश सर्वसङ्घस्य व्रातः इति न उच्यते। एकैकविशेष कश्चन पूगः इत्युच्यते। भिन्न तेषां सम्प्रदायानुसारं तेषां टैटिल् भिन्नं भवति। पूग इति भिन्नम्, अर्थकामवृत्तयः इति उक्तम्। एते भारोद्वहनादिकं कुर्वन्ति, तादृशाः व्रातः इत्युच्यन्ते। भिन्नभिन्नं। तर्हि तत्र व्राते कश्चन गणः अस्ति। एते कापोतपाक्यः। व्राते कश्चन गणः एषः कापोतपाक्यः इति उच्यते। कथं कापोतपाक्य इति शब्दस्य निष्पत्तिः भवति? कापोतपाक्य इति किमर्थम् इति चेत् कपोतान् पचति इति कपोतपाकः इति शब्दः। कपोतपाकः, कपोतान् पचति इति कपोतपाकः। कपोतान् पचति इति कपोतपाकः। कपोतान् पचति इति कपोतपाकः। स एव कापोतपाक्यः, स एव कापोतपाक्यः इति। तत्र एवमस्ति। कपोतपाकशब्दात् किं भवति? कपोतपाकशब्दात् ञ प्रत्ययः भवति। कपोतपाकशब्दात् ञ प्रत्ययः भवति। तत्र एतेन सूत्रेण भवति। व्रातस्फञो अस्त्रियाम् इति सूत्रेण स्वार्थे ञ प्रत्ययः भवति। केवलं स्मरणार्थम् एतत् सर्वं वयं प्रक्रियां तत्र कृतवन्तः, वयं जानीमः। तेन कारणेन कपोतपाकशब्दः ञ प्रत्यये सति कापोतपाक्यः आदिवृद्धि तत्र भवति। पूर्वोक्तप्रकारेण कापोतपाक्यः। स्फञन्तस्य उदाहरणमस्ति कौञ्जायन्यः इति उदाहरणमस्ति। कौञ्जायन्यः, कुञ्जादिभ्यः इति तत्र सूत्रमस्ति। तद् भवन्तः जानन्ति। तत्र कुञ्जादिभ्यः स्फञ् इति तत्र सूत्रमस्ति। कुञ्जस्य गोत्रापत्यं,
कुञ्ज गोत्रे कुञ्जादिभ्यः स्फञ् इति सूत्रमस्ति 101099 स्यात् तस्यैव पूर्वसूत्रं वादस्फञोरस्त्रियाम् इति सूत्रस्य पूर्वसूत्रमस्ति तत् तद् गोत्रे कुञ्जादिभ्यः स्फञ् इति सूत्रं तर्हि गोत्रे कुञ्जादिभ्यः स्फञ् इति सूत्रेण फञ् प्रत्ययः भवति फ इति भवति चेत् आयन आदेशः भवति कुञ्जशब्दात् कौञ्चायन इति शब्दः भवति कौञ्चायन गोत्रवाचकशब्दः कौञ्चायन अर्थात कुञ्जस्य गोत्रापत्यम् इत्यर्थे कौञ्चायन शब्दः स्फञ् स्फञ् भवति तर्हि भा भवति आयनादेशः भवति तर्हि कौञ्चायन शब्दादपि ञप्रत्ययः भवति स्फञ्यन्त अर्थात् व्रात विषये व्रात इति तस्मात् अनन्तरं स्फञ्यन्त शब्दादपि ञप्रत्ययः भवति इति सूत्रार्थः ञप्रत्ययः भवति तत्रापि तदनन्तरं कौञ्चायन्य इति रूपं भवति कौञ्चायन्य एवमेव भ्राघ्रायन्यः इति व्राघ्रायन्यः वा भ्राघ्रायन्यः वा इति भ्रघ्रायन्यः इति ब्रघ्णवंशः तेषां समूहः तत्र भ्राघ्रायन एव भ्राघ्रायन्य इति जप्रत्ययः भवति तावदेव तत्र एवं भ्राघ्रायन्यः इति उक्त्वा एषः विषयः अत्र समाप्तः तर्हि अत्र शब्दद्वयं नवीनं वयं पठितवन्तः पूगः अनन्तरं व्रातः इति एतत् किञ्चित् मनसि स्थापयतु कदाचित् लाभाय भवेत् विशिष्टशब्दाः एते सर्वे अग्रिमं सूत्रं तत्र आयुधजीविसङ्घात् ञट् वाहिकेषु ब्राह्मणराजन्यात् इति सूत्रं वाहिकेषु अब्राह्मणराजन्यात् वाहिकेषु अब्राह्मणराजन्यात् आयुधजीविसङ्घात् ञट् वाहिकेषु अब्राह्मणराजन्यात् इति दीर्घं सूत्रं सरलमस्ति विषयः किं सर्वं स्वार्थप्रत्ययाः स्वार्थे प्रत्ययाः भवन्ति आयुधजीविसङ्घात् ञट् आयुधजीवी इति पूर्वमपि आगतः शब्दः आयुधजीवी इति नवीनशब्दः नास्ति आयुधेन जीवनं कुर्वन्ति इति आयुधजीविनः तद्वयं तादृशसङ्घाः भवन्ति ते आयुधजीविसङ्घाः इत्युच्यन्ते वयं जानीमः आयुधजीवी इति पूर्वं शब्दः आगतः अस्ति इदानीं प्रथमवारं न अस्तु तर्हि तत्र पदच्छेदं पश्यामः आयुधजीविसङ्घात् ञट् आयुधजीविसङ्घात् ञट् वाहिकेषु अब्राह्मणराजन्योत् इति पदच्छेदः वाहिकाख्य ग्रामविशेषेषु इत्यर्थः इति मनोरमा तत्र मनोरमायां तावदेव अस्ति तत्र सूत्रार्थं पश्यामः वाहिकेषु यः आयुधजीविसङ्घः तद्वाचिनः स्वार्थे ञट् स्यात् इत्यर्थः स्वार्थे ञट् स्यात् इत्यर्थः संघविशेषाणामेव संघविशेषाणाम् एव सम्बन्धः अत्रापि अस्ति वाहीकदेशवासिनः ब्राह्मण अनन्तरं राजन्य भिन्न तदपि वक्तव्यं तेषु संघेषु ब्राह्मणानां संघः न स्यात् राजन्यानां संघः न स्यात् क्षत्रियाणां राजन्य इति वयं जानीमः तर्हि ब्राह्मण राजन्य जाति इतर
इतर अस्त्रजीवी संघवाचक शब्देभ्यः आयुधजीवी अस्त्रजीवी आयुधजीवी इत्युक्ते अस्त्रजीवी इत्यर्थः आयुधजीवी संघवाचक शब्देभ्यः ञट् प्रत्ययः भवति ञट् प्रत्ययः इत्युक्ते य इति अवशिष्यते ञट् प्रत्ययः इति टकारः इति भवति ञकारः इति भवति य इति अवशिष्यते ञट् प्रत्ययः भवति तर्हि इति प्रत्ययः भवति इत्यर्थः सूत्र तर्हि वाहीकदेशवासी भवेत् वाहीकदेशे भवन्ति पंजाब स्यात् गौर्वाहीकः इति स्मरतु वाहीकदेशः नाम सामान्यतः हरियाणा पंजाब तादृशप्रदेशः वाहीकः तेन कारणेन तत्रत्य जनाः सर्वे गौ इति गौर्वाहीकः इति प्रयोगः अस्ति परिभाषेन्दुशेखरकारेण कृतमस्ति गौर्वाहीकः इत्युक्ते वाहीकदेशस्थः गौ अस्ति इति बैल् इति वयं वदामः खलु गौ इति संस्कृते वदति चेत् तस्य निन्दा सम्यक् रूपेण न भासते अतो बैल् आहे इति वदति चेत् इतोपि आनन्दः वाहीकेषु यः आयुधजीविसङ्घः तद्वाचिनः स्वार्थे ञट् इति कुत्रचित् संस्कृतेन वदति चेत् किं भवति तस्य महत्त्वं न्यूनम् इति कमपि उद्दिश्य वयं किञ्चित् यदा यदा वयं किञ्चित् निन्दां कुर्मः किञ्चित् गाली श्रावणम् इत्यादिकं संस्कृतेन वदति चेत् मन्त्रोच्चारणमिव शृण्वेयात् तत्र तस्य इफेक्ट् न भवति तस्य तद् प्रादेशिकभाषा तस्य कृते बहु सबला भवति संस्कृतेन वदति तस्य श्रोतापि चिन्तयति मम प्रशंसां कृतवान् एषः इति तस्य वाहीकेषु तत्र किमस्ति आयुधजीविसङ्घः तद्वाचिनः स्वार्थे ञट् स्यात् इति उक्तं तत्र ब्राह्मणराजन्य इतर इति अस्माभिः सूत्रे अस्ति अब्राह्मणराजन्यात् इति अस्ति तर्हि ब्राह्मणराजन्य इतर आयुधसङ्घ आयुधजीविसङ्घवाचकशब्देभ्यः ञट् प्रत्ययः भवति स्वार्थे वाहीकेषु इत्यर्थः क्षौद्रक्यः माळव्यः इति गणद्वयं तत्र आयुधसङ्घ आयुधजीविनः ते तत्र किमस्ति क्षुद्रकः माळवः यद् प्रसिद्धगणराज्यमस्ति तत्र गणराज्यमस्ति एतत् क्षुद्रक अनन्तरं माळव इति एतत् सर्वं गणराज्यम् एते सर्वे आयुधजीविनः अर्थात् तत्र आयुधनिर्माणम् आयुध उपयोगः एतत् सर्वं तत्र भवति ब्राह्मणाः अपि एतादृशम् उद्योगं कुर्वन्तः आसन् तेन कारणेन अब्राह्मण इति उक्तं खलु तत्र ब्राह्मणाः अपि आयुधजीविनः आसन् यदा वयं महाभारते तत्र यदा द्रोणाचार्यः तत्र अस्ति ब्राह्मणः अस्त्रगुरुः अस्ति सः यदा आयुध एतत् करोति सः यदा वस्तुतः ब्राह्मणधर्मः नास्ति एषः परन्तु असन्ति तादृशाः अपि सन्ति यदा उदाहरणं महाभारते द्रोणाचार्यः तस्य उदाहरणम् अस्ति सः आयुधजीवी अस्ति कारणं सः अस्त्रेण जीवति न अस्त्रजीव तदेव कार्यं करोति तत्र तर्हि अस्तु क्षुद्रक इति शब्दः क्षुद्रकशब्दात् तत्र किं भवति क्षुद्रकः एव क्षौद्रक्यः तत्र विग्रहवाक्यं विशेषतया वक्तुं न शक्यते एवमेवं वक्तव्यं भवति क्षुद्रक एव क्षौद्रक्यः स्वार्थे अस्ति खलु प्रत्ययः बाल एव बालकः इव क्षुद्रकशब्दात् तत्र किं भवति क्षुद्रकशब्दात् ञट् प्रत्ययः भवति ञट् प्रत्ययः ञकार इत् भवति यकार इत् भवति ञट् क्षुद्रकादिवृद्धिः भवति ञित् अस्ति इति कृत्वा क्षौद्रक यस्य इति च इति अकारलोपः क्षौद्रक या क्षौद्रक्य इति रूपम् एवमेव माळवशब्दात् माळव्य इति शब्दः भवति टित्वमस्ति तद् ट इति अस्ति खलु टित् अस्ति टित् एतदर्थमस्ति तत्र ङीप् प्रत्ययः भवति टित्वात् ङीप् भवति एवं
क्षौद्रगी इति रूपं भवति। क्षौद्रगी इति रूपं तस्य प्रक्रियां भवन्तः जानन्ति। तत्र या इत्यस्य लोपः भवति तत्सर्वं क्षौद्रकी क्षौद्रक क्षौद्रक शब्दः क्षौद्रक्यः इति बहुवचने अस्ति। तत्र तेन कारणेन तत्र क्षौद्रक क्षौद्रकी इति शब्दः क्षौद्रकी शब्द स्त्रीत्व एव तस्य शब्दस्य निष्पत्तिं ते कृतवन्तः। तत्र क्षुद्रकी इति शब्दः क्षुद्रकी क्षम्यताम् एक न न न अकारान्त शब्दः क्षौद्रक्यः इति। तत्र यप्रत्ययस्य यकारस्य लोपः भवति। सत्यं यकारस्य लोपः भवति। तत्र ङीपप्रत्यये सति स्त्रीप्रत्ययविवरणं तथा क्षौद्रकी इति। अस्तु आयुधजीविसङ्घः इति किमर्थम् इति उक्तं। तत्र दलप्रयोजनं प्रतिपादयति। आयुधजीविसङ्घ इति किमर्थं तत्र तस्य उत्तरम् उक्तं। तत्र मल्लाः तत्र मल्लाः इति सन्ति। ते आयुधजीविनः न सन्ति। मल्लाः अपि तत्र युद्धादिकं कुर्वन्ति। ते अपि कुर्वन्ति परन्तु ते मल्लानां वैशिष्ट्यं नाम ते शरीरेण युद्धं कुर्वन्ति आयुधेन न। मल्लयुद्धं कुर्वन्ति मल्लयुद्धं कुर्वन्ति। तदनन्तरं पुनः अग्रिमं किमस्ति इतोपि एकं विवरणम् अस्ति। सङ्घ इति किमर्थम् इति आयुधजीवी इति उक्तम्। आयुधजीवी इति उक्त्वा तदनन्तरं प्रश्नः अस्ति सङ्घ इति किमर्थम् प्रश्नः। तस्य उत्तरं तत्र उच्यते। तस्य एक प्रत्युत्तरं दृश्यते सम्राट्। सम्राट् इति उदाहरणं। सम्राट् अपि आयुधजीवी भवति परन्तु तत्र किं नास्ति। सम्राट् विषये तस्य वैशिष्ट्यं नाम तत्र किमस्ति वाहिकदेशे शस्त्रजीवी व्यक्तिगतराजा अस्ति सः। सङ्घं नास्ति तत्र सङ्घत्वं नास्ति तस्मिन्। सम्राट् इति एकः व्यक्तिविशेषः। तेन आयुधजीवी अस्ति सोऽपि आयुधानाम् एतत् करोति परन्तु किमस्ति सङ्घः नास्ति व्यक्ति अस्ति। व्यक्ति अस्ति इति कृत्वा ततः एवं ञट् प्रत्ययः न भवति। पुनः वाहिकेषु इति किमर्थम् इति प्रयोगः। तर्हि तस्य उत्तरम् उक्तं वाहिकेषु इति एतदर्थमस्ति। तत्र वाहिक अन्यप्रदेशेषु यदा अन्यप्रदेशे एतादृशसङ्घः भवति तेभ्यः सङ्घेभ्यः शङ्खवाचकशब्देभ्यः अयं प्रत्ययः न भवति। शबराः इति उदाहरणं तस्य प्रत्युदाहरणं। शबराः इति प्रत्युदाहरणं दत्तं। तत्र सः वाहिकदेशात् भिन्न एक वनवासी जाति अस्ति समूहः अस्ति शबराः। शबराः इति वनवासी शबरी शबरी इति भवन्तः जानन्ति न रामायणे शबरी इति अस्ति खलु शबराः वनवासिनः। अब्राह्मण इति किमर्थमिति तत्र ब्राह्मणाः अपि तत्र एवं कुर्वन्तः आयुधजीविनः ब्राह्मणाः तेषामपि सङ्घः अस्ति परन्तु तेभ्यः तस्मात् तथा ञट् प्रत्ययस्य एतत् न भवेत् इति तथा शब्दाः तेषां कृते तथा नास्ति। यदा गोपालवाः सालङ्कायनाः इति ब्राह्मणे तद् विशेषग्रहणं करणीयं। ब्राह्मणे इति ब्राह्मण इति शब्दः अत्र नास्ति ब्राह्मणविशिष्ट कारणम् एते सर्वे तद् विशेषग्रहणं करणीयम् इति। अर्थात् गोपालवः इति अस्ति तत्र गोपालकाः ब्राह्मणाः सन्ति तत्र तदेक एकगणः अस्ति गोपालकाः इति तेषाम् एकगणः अस्ति। तत्र ब्राह्मणराजन्य इति द्वयोरपि उदाहरणं। तत्र राजन्ये तु स्वरूपग्रहणं करणीयम् इति उक्तं। तत्र शालङ्कायनो नामक राजन्यानां समूहः तत्र स्वरूपमेव कथनीयं भवति। ब्राह्मणे तद् विशेषग्रहणं करणीयं। तत्र किमस्ति यदा गोपालकानां ब्राह्मणानां समूहः तत्र अस्ति गोपालवाः इति तत्र प्रयोगः अस्ति गोपालकाः इति। गोपालकाः ब्राह्मणाः यदा गोपालनं ये कुर्वन्ति ते ब्राह्मणाः भवन्ति इति तादृशः
अस्तु अग्रे वृकाटेण्यन् इति अग्रिमं सूत्रं। वृकाटेण्यन् वृकात् तत्र टेण्यन् इति प्रत्ययः भवति। टेण्यन् इति प्रत्ययः टित् अस्ति, नित् अस्ति, टित् नित्, एण्य इति अवशिष्यते। एण्य तत्रापि आयुधजीविसङ्घः विषयः, भिन्न विषय परिवर्तनं नास्ति, आयुधजीविसङ्घ एव विषयः भवति। तत्रापि वृकः इति एकगणः वृकः। वृको नाम कश्चित् आयुधजीविसङ्घः, स एव वार्केण्यः इति उक्तं। तत्र पश्यतु, आयुधजीविसङ्घवाचकात् वृकात् स्वार्थे टेण्यन् प्रत्ययः स्यात् इत्यर्थः। टेण्यन् आयुधजीविसङ्घात् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकादित्यादिकं यथा पूर्वम्। वृकात् आयुधजीविसङ्घवाचकात् वृकात् स्वार्थे टेण्यन् प्रत्ययः भवति। टेण्यन् प्रत्ययः भवति चेत् एण्य इति अवशिष्यते। एण्य इति अवशिष्यते। तत्र एवमस्ति, वृकशब्दः, वृकशब्दात् एण्य, टेण्यन् भवति, परन्तु सङ्घस्य नाम अस्ति वृक इति। कुतः इति वयं न जानीमः, तस्मिन् विषये अधिक उल्लेखः कुत्रापि नास्ति। तत्र वाहीकस्य अनुवृत्तिरपि नास्ति अत्र। तेन कारणेन एते वाहीकदेशे वा इत्यपि वयं वक्तुं न शक्नुमः। वाहीकात् बहिरपि भवितुमर्हति, कारणं तत्र अनुवृत्तिः नास्ति, वाहीकस्य अनुवृत्तिः नास्ति। तेन वयं वक्तुं न शक्नुमः एते वाहीकदेशात् वा वाहीकदेशात् बहिस्तनजनाः वा इति वयं न, तस्मिन् विषये अधिक उल्लेखः नास्ति। वृक एण्य आदिवृद्धि, वार्क एण्य, यस्यति च इति अकारलोपः, वार्क एण्य वार्केण्य। वृ आरि भवति खलु, तदा वृद्धि भवति, वार्क इति भवति, वृक वार्क भवति। अस्तु, तर्हि तत्रापि एवमेवम् आयुध इति किमर्थम् उक्तं? जातिशब्दात् मा भूत् इति। तत्र जातिवाचक शब्दात् न भवेत्, कारणं तत्र कदाचित् वृक इति जातिवाचक शब्दः अपि स्यात्, जातिवाचक शब्दः अपि स्यात् तत्र वृक इति। तेन कारणेन तत्र अतिरिक्त तत्र एकं तु जातिवाचक शब्द, जातिशब्दः अस्ति खलु, जातिशब्दः अस्ति खलु। यदा वृकः इति वुल्फ् इति तत्र मृग, तदेक जाति अस्ति खलु, मृग प्राणिविशेषः अस्ति खलु तत्र। तदा तादृशशब्देभ्यः यदा वृक एव वार्केण्यः न भवति, वृक इति सङ्घः अस्ति चेत् वार्क आयुधजीविनः भवन्ति चेत् भवन्ति, तावत्। अस्तु, अग्रे गच्छामः। दामन्यादि त्रिगर्त षष्ठाच्छः इति अग्रिमं सूत्रम्। दामन्यादि त्रिगर्त षष्ठात् छः, दामन्यादि गणः अस्ति। दामन्यादिभ्यः त्रिगर्त षष्ठेभ्यः च आयुधजीवी संख्यवाचिभ्यः स्वार्थे छ प्रत्ययः स्यात् इति छ प्रत्यय विधायकं सूत्रम्। छ प्रत्यय विधायकं सूत्रम्। तत्र आयुधजीवी संघात् इति अनुवर्तते, आयुधजीवी संघात् इति अनुवर्तते। तत्र
तत्र एवमस्ति दामन्यादिगणः गणपाठः द्रष्टव्यः भवति। तत्र गणः दामन्यादि दामनी औलपी इत्यादि गणाः भवन्ति। संख्या तत्र शब्दाः भवन्ति बैजवापि औदकी औदङ्की अच्युतन्ति इत्यादि शब्दाः तत्र बहवः सन्ति। शाकुन्तकी आगितन्ति औडवी काकदन्तकी शात्रुन्तपि सार्वसेनि बिंदु बैन्दवी तुलभ मौञ्जायनि काकन्ति सावित्री पुत्र इति दामन्यादि गणः। एतस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः शब्देभ्यः इति एकः। त्रिगर्त षष्ठश्चेति इति तत्र आयुधजीविनां हि षड् वर्गाः भवन्ति। तत्र षष्ठः अस्ति त्रिगर्तः, त्रिगर्त षष्ठः इति मनोरमायां तत्र विवरणं दत्तमस्ति। तेषु कश्चन एकवारं तत्र मनोरमां पश्यामः। आयुधजीविनां हि षड् वर्गाः भवन्ति। तत्र षष्ठः त्रिगर्तः वर्गः, तेभ्यः षड् वर्गेभ्यः इति यातः। के ते त्रिगर्तषष्ठाः इत्यतः कौण्डोपरथः, दाण्डकिः, क्रौष्टुकिः, जालमानिः, ब्राह्मगुप्तः, जालकिः इत्येतान् त्रिगर्तषष्ठान् आहुः इत्यर्थः। एते त्रिगर्तषष्ठ इति एते गणः, एतेषां गणः अस्ति। त्रिगर्तः षष्ठो वर्गः, येषां ते त्रिगर्तषष्ठाः इति आहुः। त्रिगर्तषष्ठांस्तु कौण्डोपरथ दाण्डकी कौष्टुगिर्जालमानिश्च ब्रह्मगुप्तोऽथ जालकी इति तत्र श्लोकरूपेण तत्र दत्तमस्ति। दामनीयः इत्यादि तत्र भवन्ति। तत्र त्रिगर्तः इति त्रिगर्तः षष्ठः तत्र एवम् अस्ति। तत्र एवमस्ति। दायिनी आदि एक विषयः उक्तः। तदनन्तरम् अपरसमुदायः अस्ति। यदा एकगणस्य अन्ति षष्ठगणः त्रिगर्तः इति भवति। एक तत्र तत्र षष्ठ तत्र किमस्ति? कौण्डोपरथः, दाण्डकी, क्रोष्ठकी, जालमानी, ब्राह्मगुप्त, जानकी। जालकी वा जानकी वा? एतेभ्यः शब्देभ्यः अपि स्वार्थे किं भवन्ति? किं भवन्ति? एतका छप्रत्ययः भवति इत्यर्थः। छप्रत्ययः भवति एतेभ्यः शब्देभ्यः। तर्हि दामन किं किं भवति? पुनरेकवारं पश्यामः। दामन्यादिगणपठितशब्देभ्यः, तदनन्तरं त्रिगर्तषष्ठात्, त्रिगर्त इति तत्र गणः, तत्र षण्णां गणः, तेभ्यः च किं भवति? षष्ठेभ्यः च आयुधजीविसङ्खवाजिभ्यः स्वार्थे छ प्रत्ययः स्यात् इति सूत्रार्थः तु स्पष्टः। गणद्वयम्, एकत्र षड् सन्ति, अपरत्र गणस्य पूर्णशब्दाः भवन्ति। तत्र दामन्यादिभ्यः त्रिगर्तषष्ठेभ्यः त्रिगर्तषष्ठशब्दाः एते कौण्डोपरथ, दाण्डकी, क्रौष्टुगिर्, जालमानि, ब्रह्मगुप्तोऽथ जालकी इति एते षड् गणाः। एतेभ्यः तदेव उक्तं त्रिगर्तः षष्ठः वर्गः, येषां ते त्रिगर्तषष्ठाः इति। तर्हि तत्र प्रथमम् अस्ति दामनीयः। दामनः, दामनीयः, दामनीयौ, दामनयः इति स्वरूपमस्ति तस्य। दामनिरेव दामनीयः, दामनिरेव दामनीयः। त्रिगर्त, कौण्डोपरथ, दाण्डकी, क्रौष्टुकी, जालमानी। दामन शब्दः, दामन शब्दात् दामनी इति शब्दः। दामनी वाहिकेतर शब्द स्तङ्गः अस्ति, वाहिके नास्ति, वाहिकेतर। मम तत्र पुस्तके कुत्रचित् लिखितमस्ति बलूचिस्तान् इति। इदानीं यदुच्यते बलूचिस्तान्,
तादृश तत्र तस्मिन् अफगानिस्तान पाकिस्तान तत्र पार्श्वे अस्ति बलूचिस्तान इति तत्र उत्तरपश्चिमभागे तत्र ते दामनी इति सङ्घः आसीत् इति युद्धविशारदाः दामनी दामनी शब्दात् छ प्रत्ययस्य यादेशः छ प्रत्ययस्य यादेशः भवति चेत् दामन यस्य चेत् अकारलोपे दामनीय इति शब्दः भवति दामनीयः दामनीयो भवति बहुवचने तु तत्र लुक्लोपः भवति तद्राजसंज्ञा भवति तत्र तद्राजसंज्ञा भवति इति कृत्वा प्रत्ययस्य लुक्लोपः भवति तेन कारणेन दामनयः इति रूपं भवति दामनी दामनयः इति रूपं भवति एवमेव तस्मिन् गणे अपरः कश्चन शब्दः अस्ति तस्यापि उदाहरणरूपेण तत्र दत्तमस्ति औलपि औलपि इति कश्चन गणः एतत् कुत्र अस्ति इति न ज्ञायते औलपि औलपिरेव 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 औलपीयः औलपि एव औलपीयः एवमेव भवति औलपि शब्दात् छ प्रत्ययः इ आदेशः औलपीय इति शब्दः भवति एवमेव औलपीयः औलपीयः औलपीयौ औलपयः इति सिद्धं भवति तत्र त्रिगर्तषष्ठस्य उदाहरणमस्ति कौण्डोपरथीयः इति कौण्डोपरथशब्दः त्रिगर्तप्रदेशे अस्ति सङ्घराज्यमस्ति तत् त्रिगर्त इति त्रिगर्तम् इति वदति परन्तु तत्र अस्ति खलु रावी व्यास सतलज इति नदीत्रयम् एते एतासां नदीनां मध्ये यः प्रदेशः भवति सः प्रदेशः त्रिगर्तः इति उच्यते त्रिषु भागेषु नदी अस्ति त्रिगर्त इति प्रयोगः भवति कौण्डोपरथ शब्दात् छ प्रत्ययः कौण्डोपरथ शब्दात् छ प्रत्ययः भवति चेत् आदेशः भूत्वा कौण्डोपरथीयः इति रूपं भवति तत्र इतोपि एकः शब्दः तत्र इतोपि दत्तः दाण्डकी इत्ये दाण्डकीरेव दाण्डकी एव दाण्डकीयः दाण्डकी इति शस्त्रजीविनां प्रदेशः एतद् त्रिगर्त इति वदति इदानीन्तन जलन्धर इति यदुच्यते न जलन्धर सः प्रदेशः महाभारते अपि एकः त्रिगर्तः अस्ति महाभारते अपि त्रिगर्तः अस्ति महाभारते त्रिगर्थः इति कश्चन योद्धा आसीत् दुर्योधनपक्षतः युद्धं करोति स्म तदनन्तरं पुनः अग्रे किमस्ति दण्डकी अस्तु दण्डकी इति विषये अधिक अहं तदेव पश्यन् अस्मि तस्मिन् विषये अधिक उल्लेखः अस्तु अग्रे किमस्ति दामनीयो दामनीयः औलपि औलपीयः त्रिगर्त कौण्डोपरथीयः दाण्डकीयः अस्तु अग्रिमं सूत्रं परश्वादि यौधेयादिभ्यो अणञौ इति गणः अस्ति परश्वादिगणः यौधेयादिगणः आयुधसङ्घवाचिभ्यः आयुधसङ्घविषयः एव आयुधजीविसङ्घात् इति अनुवर्तते आयुधजीविसङ्घविषयः तत्रापि एकः गणः अस्ति किमस्ति परश्वादिगणः तदनन्तरं पुनः यौधेयादिगणः परशु असुर रक्षस वाक्लीक वयस वसु मरुत् सत्वत् दशार्ह इत्यादि तत्र यौधेय कौशेय शौक्रेय शौभ्रेय धौर्तेय धार्तेय इत्यादि इत्यादि शब्दाः कुत्र उशीनरपर्यन्तं यौधेयादिगणः तर्हि एतेषु गणेषु ये शब्दाः भवन्ति तेभ्यः आयुधजीविसङ्घवाचिभ्यः परश्वादि यौधेयादिभ्यः क्रमशः अणञ् भवति परश्वादिगणात् अणु भवति यौधेयादिगणात् अञ् भवति
अन्य भवति इत्यर्थः। तत्र यथासंख्यम् अनुदेशः, यथासंख्यम् अनुदेशः। तत्र किं भवति, प्रथमं तु तदस्ति यथासंख्यं भवति। परश्वादिगणपठितशब्देभ्यः अण् प्रत्ययः स्यात्, यौधेयादिगणपठितशब्देभ्यः अन्य प्रत्ययः स्यात् इत्यर्थः। यथासंख्य परिभाषा भवति। विशेषतया अधिकविवरणं करणीयं नास्ति। जानन्ति आयुधजीवी संघवाजी शब्दाः एते क्रमात् अणजौ स्तः इति स्मर्ते। पर्शवः, पर्शु एव पर्शवः। पर्शु नामक आयुधजीवी संघमस्ति। पर्शु तेभ्यः, तथा पर्शु इति शब्दात् पर्शुः एव पार्शवः। पर्शु शब्दात् अण् प्रत्ययः भवति। पर्शु शब्दात् अण् प्रत्ययः भवति, अकारः भवति, आदिवृद्धिः भवति, और गुणः भवति तत्र। अस्तु, अग्रिमः शब्दः दत्तः अस्ति। तत्र सिद्धरूपं दत्तमस्ति पार्शवः, पार्शवो, पर्शवः। तत्र अन्तिमे तत्र अण् प्रत्ययस्य लोपः भवति इति विषयः अस्ति। यौधेयः, यौधेयौ, यौधेयाः। यौधेय शब्दात् अन्य प्रत्ययः भवति। तत्र यौधेय शब्दः एव अस्ति, यौधेयः एव यौधेयः, यौधेयः एव यौधेयः। भेदः नास्ति। कारण युधा इति शब्दः अस्ति, तदा ठक् प्रत्ययान्तः शब्दः अस्ति यौधेयः, युधा शब्दः। तर्हि यौधेय शब्दात् अन्य भवति चेत् एवमेव भवति। यौधेय स्त्रीत्वविवक्षा मध्ये भेदः भवति, तदर्थम् अन्य। तत्र अधिकभेदः नास्ति। यौधेयः। अस्तु, तावदेव अस्ति तत्र। अभिजित्, विदभृत्, शालावत्, शिखावत्, शमीवत्, ऊर्णवत्, श्रुमत् इति शब्दाः। अभिजित्, विदभृत्, छालावत्, शिखावत्, शमीवत्, ऊर्णावत्, श्रुमत् इति तत्र तत् मिलित्वा सूत्रमस्ति। अभिजित्, विदभृत्, छालावत्, शिखावत्, शमीवत्, ऊर्णवत्, श्रुमदनो यज्ञ इति। पठितुं किञ्चित् पदच्छेदं कृत्वा पठनं योग्यं भवति, सरलं भवति, अन्यथा पठितुं किञ्चित् कष्टं भवति। अभिजित्, विदभृत्, शालावत्, शिखावत्, शमीवत्, ऊर्णावत्, श्रुमत् एतेषां समाहारद्वन्द्वः। तत्र एतेभ्यः वस्तुतः किं भवति, अणः अण प्रत्ययः भवति, तस्य यञ् भवति इति। अणः यञ् भवति। यञ् प्रत्ययः भवति इत्यर्थः। पश्यतु, अभिजितादिभ्यः अण्णन्तेभ्यः स्वार्थे यञ् स्यात्। स्वार्थे यञ् स्यात्। अभिजितादिभ्यः अण्णन्तेभ्यः स्वार्थे यञ् स्यात् इत्यर्थः। तर्हि यणन्तेभ्यः भवति, तत्र अणन्तेभ्यः भवति। अणन्तेभ्यः तत्र यदा अभिजितः अपत्यम् इति पश्यतु। अभिजितः अपत्यम् इत्यर्थे अण् प्रत्ययः भवति। अभिजितः अण् प्रत्ययः भवति चेत् आभिजितः इति शब्दः भवति। आभिजितः इति अण् प्रत्ययान्तः शब्दः।
तर्हि तादृश अण् प्रत्ययान्त शब्दात् पुनः किं भवति अनेन सूत्रेण स्वार्थे यञ् प्रत्ययः भवति। यञ् प्रत्ययः भवति। यदा अभिजितः अपत्यम् आभिजितः इति अण्णन्त शब्दः अण् भवति। आभिजित शब्दादि यञ् प्रत्ययः भवति चेत् आभिजित्यः इति प्रयोगः भवति। तर्हि आभिजितः एव अभिजित्यः, आभिजितः एव अभिजित्यः, कारणं स्वार्थे अस्ति प्रत्ययः। अण्णन्त शब्दः आभिजितः, मूलशब्दः अभिजितः, अभिजित शब्दः अभिजित् इति शब्दः, अभिजित् इति शब्दात् अभिजितः अभिजितः वंशः इत्यर्थे अभिजित् शब्दात् अभिजितः अपत्यम् इत्यर्थे अभिजित् शब्दात् अण् प्रत्ययः, तर्हि आभिजित इति शब्दः। तस्मात् स्वार्थे यञ् प्रत्ययः, यञ् प्रत्ययः भवति चेत् पुनः अन्तिम आकारस्य लोपः भवति, आभिजित्य इति रूपं भवति, आभिजित्य। अत्र आयुधजीवी विषयः निवृत्तः, स विषयः समाप्तः। इदानीम् अत्र तन्नास्ति। एवमेवम् अपरः शब्दः अस्ति वैदभृत्यः। यदा मूलशब्दः अस्ति विदभृत्, विदभृत् इति मूलशब्दः, तस्य अपत्यं विदभृतः अपत्यम् इत्यर्थे अण् प्रत्ययः भवति, वैदभृतः इति रूपं भवति। वैदभृत शब्दात् स्वार्थे यञ् प्रत्ययः भवति अनेन सूत्रेण, तेन वैदभृत्यः इति रूपं भवति, वैदभृत्यः। किमुक्तं मया? भवताभिः कृतं स्यात् इदानीं। शालावत्, शालावत् इति शब्दः, शालावत् इति शब्दस्य अण् प्रत्ययान्तः शालावतः इति भवति, तस्मात् शालावत्यः इति शब्दः भवति। एवमेवं शिखावतः इति शिखावत् इति शब्दः भवति, तस्मात् शैखावत् इति भवति, शैखावतः भवति, शैखावत्यः इति भवति। शामीवत्यः, और्णावत्यः, एवमेवं तत्सर्वम् एवमेव शब्दाः। तत्र शामीवत्यः इति शमीवत् इति शब्दात् भवति, ऊर्णावत् इति शब्दात् और्णावत्यः इति भवति। श्रुमत् इति शब्दः, श्रुमत् इति शब्दात् श्रुमतः, श्रुमत् श्रुमतः श्रुमत् श्रौमत्यः, श्रुमत् श्रौमतः श्रौमत्यः। एवं मूलशब्दः करणीयः, अनन्तशब्दः करणीयः, यञन्तशब्दः करणीयः। मूलचेत् अभिजित्, आभिजितः, आभिजित्यः, विदभृत्, वैदभृतः, वैदभृत्यः, शालावत्, शालावतः, शालावत्यः, शिखावत्, शैखावतः, शैखावत्यः, शमीवत्, शामीवतः, शामीवत्यः, ऊर्णवत्, और्णवतः, और्णवत्यः, श्रुमत्, श्रौमतः, श्रौमत्यः इति रूपाणि भवन्ति। अहं पश्यामि अत्र।